सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। हस्ते प्रकाशः। कश्चन ग्रामः। ग्रामात् अनतिदूरे एकं वनं। वने पर्वतः। तत्र कश्चन सन्यासी वसति स्म। ग्रामयुवकः कश्चन तं द्रष्टुमिच्छन् ग्रामात् प्रस्थितः। सः यावत् पर्वतसमीपं गतवान् तावता सूर्यास्तः जातः। यदा पर्वतस्य अर्धभागः आरूढः तदा अन्धकारः जातः। अग्रे किम् अस्ति इति द्रष्टुं न शक्यते स्म। अयं पर्वतः भयङ्करः अस्ति। अज्ञात्वा पादं स्थापयेयं चेत् मरणं निश्चितमेव। अतः अग्रे गमनं मास्तु इति चिन्तयन् सः तत्रैव स्थितवान्। तावता हस्तेन दीपं गृहीत्वा उपरि गच्छन् कश्चित् तेन लक्षितः। तदा एतस्य धैर्यमागतम्। सः पुनः अग्रे प्रस्थितवान्। उपरि आगत्य यदा दृष्टं तदा युवकस्य महत् आश्चर्यं जातम्। यतः सः आसीत् कश्चन वृद्धः। युवकः तम् अपृच्छत्, आर्य, एतादृशे अन्धकारे लघुदीपं स्वीकृत्य कथं भवान् गच्छति? वृद्धः अवदत्, हस्ते दीपः स्यात् चेत् पादयोः प्रकाशः भवति। अन्यत् किम् आवश्यकम् अग्रे गमनाय? युवकः पुनः अपृच्छत्, अयं प्रकाशः पर्याप्तः किम्? यत् दूरम् अतिक्रान्तं तद्विषये मम चिन्ता कापि नास्ति। अग्रे यत् गन्तव्यं तद्विषये अपि नास्ति चिन्ता। इदानीं यानि कानिचन पदानि स्थापनीयानि तदर्थम् एषः प्रकाशः पर्याप्तः इति अवदत् वृद्धः। आर्य, अहमपि भवता सह आगच्छेयं किम्? इति अपृच्छत् युवकः। अस्तु, किमर्थम् उपरि गच्छति भवान्? इति वृद्धः पृष्टवान्। तदा युवकः अवदत्, तत्र कश्चन सन्यासी अस्ति। अहं तं द्रष्टुमिच्छामि इति। सूर्योदयः जातः। उभौ अपि आश्रमं प्राप्तवन्तौ। तत्र युवकेन ज्ञातम् यत् यं द्रष्टुम् अहम् आगतः सः सन्यासी अयमेव इति। युवकः अवदत्, अहं जीवने पूर्णत्वं प्राप्तुमिच्छामि। भवतः मार्गदर्शनम् आवश्यकम् इति। तदा सन्यासी हसन् उक्तवान्, आगमनसमये एव भवतः प्रश्नस्य उत्तरं मया दत्तम्। पुरतः पृष्ठतः वा विद्यमानान् विषयान् अचिन्तयित्वा हस्ते विद्यमानान् विषयान् स्वीकृत्य जीवनीयम् इति तु जीवनतत्त्वम्। भूतकालस्य भविष्यत्कालस्य वा विषये चिन्ताम् अकृत्वा वर्तमानप्रकाशे जीवितुं प्रयत्नः करणीयः इति तस्य तात्पर्यम् इति। तस्य वचनैः सन्तुष्टः युवकः सन्तोषेण ग्रामं प्रति निर्गतवान्।